కర్జముక్తి ఋణమోచన మహాగణపతిస్తోత్ర పహన ఓం స్మరామి దేవదేష వక్రతుండం మహాబలం షడక్షరం కృపా సింధు నమామి ఋణముక్త మహాగణపతిం మహాసత్వం మహాబలం మహావిఘ్నరం సౌమ్యం నమామి ఋణముక్త ఏకాక్షరం ఏకదంతం ఏకబ్రహ్మ సనాతనం एकमेवा द्वितीयं च नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्ये पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्ये पूज्यमानं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये नमामि ऋणमुक्तये तृणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणश्चेदो भविष्यति ॐ स्मरामि देव देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपा सिन्धु नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकब्रह्मसनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्ये पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनम् कृष्णपुष्ये पूज्यमानं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानम् नमामि ऋणमुक्तये नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानम् नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नाहरं देवं नमामि ऋणमुक्तये नमामि ऋणमुक्तये यपठे तृणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणश्चेदो भविष्यति ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपा नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्ये पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्ये पूज्यमानं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋन्मुक्तये नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये भद्रजातं उच्च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये नमामि ऋणमुक्तये यठे तृणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणश्चेदो भविष्यति ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलम् षडक्षरं कृपा सिन्धु नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनम् सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्ये पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्ये पूज्यमानं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं పీతపుష్పే పూజ్యమానం నమామి ఋణముక్త నీలాంబరం నీలవర్ణం నీలగంధానులేపనం నీలపుష్పే పూజ్యమానం నమామి ఋణముక్త ధూమ్రాంబరం ధూమ్రవర్ణం ధూమ్రగంధానులేపనం ధూమ్రపుష్పే పూజ్యమానం నమామిరుణముక్త సర్వాంబరం సర్వర్ణం సర్వంధానులేపనం सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये नमामि ऋणमुक्तये यप्पठे तृणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणश्चेदो भविष्यति ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपा सिन्धु नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्ये पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्ये पूज्यमानं नमामि ऋणमुक्तये <mí> पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये भद्रजातम् च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नाहरं देवं नमामि ऋणमुक्तये नमामि ऋणमुक्तये यपठे तृणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणश्चेदो भविष्यति ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपा सिन्धु नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये एकाक्षरमेकदन्तम् एकब्रह्म एक सनातनम् एकमेवा द्वितीयं च नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्ये पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्ये पूज्यमानं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये भद्रजातम् च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये नमामि ऋणमुक्तये यठे तृणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणश्चेदो भविष्यति ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपा सिन्धु नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकब्रह्म सनातनम् एकमेवा द्वितीयं च नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्ये पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्ये पूज्यमानं नमामि रुणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये भद्रजातम् च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नाहरं देवं नमामि ऋणमुक्तये नमामि ऋणमुक्तये यठे तृणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणश्चेदो भविष्यति ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपा सिन्धु नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकब्रह्मसनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्ये पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनम् कृष्णपुष्ये पूज्यमानं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे नील पूज्यमानं नमामि धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नाहरं देवं नमामि ऋणमुक्तये नमामि ऋणमुक्तये यपठे तृणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणश्चेदो भविष्यति ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपा सिन्धु नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनम् सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्ये पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्ये पूज्यमानं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये भद्रजातम् च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये नमामि ऋणमुक्तये यपठे तृणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणश्चेदो भविष्यति ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपा सिन्धु नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकब्रह्म सनातनम् एकमेवा द्वितीयं च नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्ये पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्ये पूज्यमानं नमामि रुनमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये भद्रजातम् च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये नमामि ऋणमुक्तये यठे तृणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणश्चेदो भविष्यति ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपा सिन्धु नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकब्रह्मसनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्ये पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनम् कृष्णपुष्ये पूज्यमानं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नाहरं देवं नमामि ऋणमुक्तये नमामि ऋणमुक्तये यपठे तृणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाम्भ्यन्तरे चैव ऋणश्चेदो भविष्यति